नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। मिथ्यात्वानुमाने सिद्धसाधनवारणाय सम्बन्धविशेषः निवेशनीयः, अवच्छेदकविशेषश्च निवेशनीयः इत्युक्तम्। यतो हि येन सम्बन्धेन तद्वता प्रतीतिः, तद्भिन्नसम्बन्धेन तदभावः तत्र सिद्धः इति कृत्वा येन सम्बन्धेन तेनैव सम्बन्धेन तदभावः, येन सम्बन्धेन तद्वत्वं स्वप्रकारकप्रतीतिविशेष्यत्वं तेनैव सम्बन्धेन तदभावः इत्येवं सम्बन्धविशेषो निवेशनीयः। एवं च यदवच्छेदेन प्रतीतिः तदवच्छेदेनैव अत्यन्ताभावः इति निवेशनीयम्। अन्यथा कपिसंयोगाभावस्य केवलान्वयित्वेन सर्वत्र विद्यमानत्वेन कपिसंयोगाधिकरणे तदभावस्य सिद्धत्वेन सिद्धसाधनं भवति, दोषो भवति अनुमाने। तद्वारणाय अवच्छेदकविशेषः निवेशनीयः इत्युक्तम्। तत्र वाक्यं येन रूपेण यदधिकरणतया यत् प्रतिपन्नं तेन रूपेण तन्निष्ठात्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इति। अत्र मया ह्यः व्याख्यानकाले येन रूपेण यदधिकरणतया यत् प्रतिपन्नम् इत्यत्र यदधिकरणतया इति शब्दस्य यदधिकरणकतया इति व्याख्यानं कृतम्। अनन्तरम् आलोच्यते तथा नापेक्ष्यते। यदधिकरणतया इत्यस्य यदधिकरणतया इत्येव अर्थः, अधिकरणकतया इति अर्थो मास्तु। येन रूपेण यदधिकरणतया यत् प्रतिपन्नम् इत्युक्तं खलु। तत्र येन रूपेण तच्च रूपं सम्बन्धविशेषः अवच्छेदकविशेषश्च इति। तर्हि कः अर्थो लभ्यते? यत्सम्बन्धावच्छिन्न आधेयता निरूपिता यन्निष्ठा अधिकरणता, यदवच्छिन्ना अधिकरणता, तादृश अधिकरणतया यत् प्रतिपन्नं तेन रूपेण इत्युक्ते तेन सम्बन्धेन तेन च अवच्छेदकविशेषेण अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इति पर्यवस्यति। तर्हि सिद्धसाधनं वारयितुं शक्यते। यतो हि कपिसंयोगस्य येन रूपेण इत्युक्ते येन सम्बन्धेन येन च अवच्छेदकविशेषेण इत्युक्तं खलु। तस्मात् समवायसम्बन्धेन कपिसंयोगः यदवच्छेदेन वृक्षे वर्तते, अग्रावच्छेदेन वृक्षे वर्तते, तत्रैव तेनैव अवच्छेदकविशेषेण तेनैव च सम्बन्धविशेषेण तस्य अत्यन्ताभावस्तु परमते न सिद्धः। अस्माभिश्च अनेन अनुमानेन साध्यते मिथ्यात्ववादिभिः। एवञ्च अस्माभिः प्रयोगः यदा क्रियते ततः पूर्वम् इदं न सिद्धम् इति कृत्वा सिद्धसाधनदोषो नास्ति इत्येवं रीत्या स्थितं। दोषास्तु वारिताः। इदानीम् उच्यते यदि पुनः इति। अस्य अग्रिमस्य ग्रन्थस्य तात्पर्यार्थः मया ह्यः एव उक्तः। इदानीं पङ्क्त्यर्थं विशेषेण परिशीलयामः। यदि पुनः ध्वंसप्रागभावप्रतियोगित्वमिव अत्यन्ताभावप्रतियोगित्वमपि आकाशादौ न स्यात् इति।
मया ह्यः उक्तः सारांशः यदि स्मर्यते तर्हि वेगेन अर्थबोधो भवति। किमासीत्? आकाशात्यन्ताभावस्य केवलान्वयित्वं मास्तु इति यदि अस्माभिः साधयितुं शक्यते, आकाशात्यन्ताभावः सर्वत्र वर्तते इत्ययं पक्षः यदि खण्डयितुं शक्यते, एवमेव कपिसंयोगाभावस्यापि केवलान्वयित्वं यदि वारयितुं शक्यते, तर्हि एतत् निवेशनं नापेक्ष्यते इत्याशयः। तदेव इदानीं साधयति। ध्वंस प्रागभाव प्रतियोगित्वमिव अत्यन्ताभाव प्रतियोगित्वमपि आकाशादौ न स्यात् इति। पश्यन्तु, आकाशस्य ध्वंस प्रतियोगित्वं नैयायिकैः नाङ्गीक्रियते, नित्यत्वं स्वीक्रियते। एवं प्रागभाव प्रतियोगित्वमपि आकाशस्य नाङ्गीक्रियते, यतोहि उत्पत्तिर्नाङ्गीक्रियते। एवञ्च आकाशस्य उत्पत्तिर्नास्ति, नाशोऽपि नास्ति इति कृत्वा यथा आकाशे ध्वंस प्रतियोगित्वं नास्ति, प्रागभाव प्रतियोगित्वमपि नास्ति, तथा अत्यन्ताभाव प्रतियोगित्वमपि मास्तु इति। एवञ्च किमायातम्? आकाशात्यन्ताभावः सर्वत्र वर्तते इत्ययं सिद्धान्तो मास्तु। तदुच्यते। यदि पुनः ध्वंस प्रागभाव प्रतियोगित्वमिव अत्यन्ताभाव प्रतियोगित्वमपि आकाशादौ न स्यात्। कुतः? साधकमानाभावस्य तुल्यत्वात् इति। आकाशस्य ध्वंस प्रतियोगित्वं कुतो नास्ति, प्रागभाव प्रतियोगित्वं कुतो नास्ति इति पृष्टे तत् साधकमानं नास्ति इत्यर्थः। आकाशस्य नाशः नैव साधयितुं शक्यते, आकाशस्य उत्पत्तिरपि नैव साधयितुं शक्यते, प्रत्यक्षेण वा अनुमानेन वा। तस्मात् आकाशे ध्वंस प्रतियोगित्वं प्रागभाव प्रतियोगित्वं च नाङ्गीक्रियते इति नैयायिकाः वदेयुः। तर्हि तुल्यरीत्या तुल्यन्यायेन आकाशस्य अत्यन्ताभाव प्रतियोगित्वं साधयितुमपि किमपि प्रमाणं नास्ति इति उच्यते। अयमर्थः साधकमानाभावस्य तुल्यत्वात् इति। आकाशस्य अत्यन्ताभावं साधयितुं मानं नास्ति इत्यर्थः। तदा इदम् उपपादनीयं। मानं नास्ति इति कथनमात्रेण कथं? प्रत्यक्षं नास्ति, अनुमानं नास्ति इति निरूपणीयं खलु। पश्यामः, आकाशात्यन्ताभावः सर्वत्र वर्तते इति भवतः सिद्धान्तः खलु। किं तत्र प्रत्यक्षं प्रमाणं भवति वा? न। यतोहि आकाशो नास्ति, इह आकाशो नास्ति इति प्रतीतिरस्ति वा? नास्ति। इह आकाशो नास्ति इति प्रतीति खलु आकाशस्य अत्यन्ताभावसाधिका। तर्हि इयं प्रतीतिस्तु नास्ति। तदेव उक्तम्, आकाशो नास्ति इति प्रत्यक्षप्रतीत्यसम्भवात्। तस्मात् आकाशात्यन्ताभावः सर्वत्र वर्तते इत्ययं सिद्धान्तः प्रत्यक्षमूलको न, प्रत्यक्षेण तथा साधयितुं न शक्यते। तर्हि अनुमानं वक्तव्यम्। आकाशाभावः सर्वत्र वर्तते इति साधयितुं किम् अनुमानमस्ति इति प्रष्टव्यम्। आकाशाभावः केवलान्वयी, केवलान्वयित्वमेव खलु सर्वत्र विद्यमानत्वं नाम केवलान्वयित्वम्। तर्हि आकाशात्यन्ताभावस्य केवलान्वयित्वसाधकं किञ्चित् अनुमानं पश्यामः। किमपि अनुमानं वक्तव्यम्। आकाशात्यन्ताभावः केवलान्वयी, कश्चन हेतुः प्रयोक्तव्यः। हेतौ तात्पर्यं नास्ति यः कोऽपि हेतुः प्रयुज्यताम्। वृत्तिमत् अवृत्तिमत् प्रतियोगिका अत्यन्ताभावत्वात् इत्यस्तु। आकाशः अवृत्तिपदार्थः, तस्मात् आकाशाभावः आवृत्तिपदार्थप्रतियोगिका अत्यन्ताभावो भवति। एवञ्च यतः आकाशाभावः आवृत्तिपदार्थप्रतियोगिका अत्यन्ताभावः, अत एव सः केवलान्वयी, आकाशाभावः केवलान्वयी इति साधयामि इति परः वदेत्। तस्य आशयोऽपि स एव खलु। आकाशः आवृत्तिपदार्थः, तर्हि सः कुत्रापि नास्ति।
इत्युक्ते वृत्तिनियामकसम्बन्धेन नास्ति तर्हि तस्य अत्यन्ताभावः सर्वत्र वर्तते इत्येव खलु तस्य आशयः। तस्मात् आकाशाभावः केवलान्वयी आवृत्तिमत् प्रतियोगिक अत्यन्ताभावत्वात् इत्येवं यदि अनुमानं प्रयुज्यते तेन अनुमानेन साध्यं सिद्ध्यति वा इत्युक्ते न सिद्ध्यति इति वदति। कुतः? अनुमाने च अनुकूलतर्काभावात् इति। अनुमाने अनुकूलतर्को नास्ति। सामान्यतो दृष्टमात्रेण ध्वंसप्रागभावप्रतियोगित्वस्यापि सिद्धिप्रसङ्गात् इति। सामान्यतो दृष्टमात्रेण यदि किञ्चित् साध्यते, किमपि साध्यं कुत्रचित् पक्षे साध्येत तर्हि अनिष्टम् अन्यदपि सिद्ध्येत्। आकाशे ध्वंसप्रतियोगित्वमपि सिद्ध्येत्, प्रागभावप्रतियोगित्वमपि सिद्ध्येत् इति अनिष्टं स्यात्। कः अभिप्रायः इत्युक्ते पश्यन्तु, युष्माभिः कश्चन हेतुः प्रयुक्तः, तावन्मात्रेण साध्यं सिद्ध्यति इति न मन्तव्यं। हेतुसाध्ययोः क्वचित् समानाधिकरण्यं दृष्टम् इत्येतावता व्याप्तिग्रहो भवति इत्यपि नास्ति। यतोहि अप्रयोजकत्वशङ्कायां कृतायां तद्वारकः अनुकूलतर्कः सर्वत्र अपेक्ष्यते। इत्थमेव अनुमानं प्रवर्तते। अन्यथा अनिष्टमपि सिद्ध्येत् अनुमानेन। अनिष्टमपि किमपि आपतेत्। आकाशः केवल आकाशाभावः केवलान्वयी इति यदा साध्यते तत्र कश्चित् हेतुः प्रयुज्यते तर्हि कश्चित् पृच्छेत् आकाशाभावस्य केवलान्वयित्वं मास्तु, हेतुरस्तु, साध्यं मास्तु इति पृष्टे तत्र किञ्चित् बाधकं वक्तव्यं युष्माभिः। यद् आकाशाभावस्य केवलान्वयित्वं न स्यात् तर्हि किं बाधकम्? आकाशाभावः सर्वत्र वर्तते इत्येतं नाङ्गीक्रियते चेत् किं भवता बाधकं वक्तुं शक्यते? किमपि बाधकं वक्तुं न शक्यते इति आशयः। एवञ्च अनुकूलतर्कं विनापि यदि किमपि साधयेत् तर्हि युष्मदनिष्टमपि साधयितुं शक्येत। पश्यन्तु, उदाहरणं वदामि। आकाशः ध्वंसप्रतियोगी, आकाशघट अन्यतरत्वात् घटवत् इत्यहम् एकम् अनुमानं वदामि। आकाशः ध्वंसप्रतियोगी, घट अन्यतरत्वात्। किमपि वक्तुं शक्यते। आकाशघट अन्यतरत्वात् घटवत्। पश्यन्तु, इदम् अनुमानं। घटे दृष्टान्ते हेतुरस्ति। आकाशत्व घटत्व अन्यतरत्वादिति भवतु, किमपि हेतुः कल्पयितुं शक्यते। घटे आकाशत्वं नास्ति, घटत्वमस्ति। आकाशत्वाभावेपि घटत्वमस्ति, तर्हि आकाशत्व घटत्व अन्यतरवत्वम्, आकाशत्व घटत्व अन्यतरवत्वं घटे अस्ति। आकाशत्वाभावेपि घटत्वस्य सत्वात् ध्वंसप्रतियोगित्वरूपं साध्यं च अस्ति। घटे ध्वंसप्रतियोगित्वरूपं साध्यं च अस्ति इति कृत्वा हेतुसाध्ययो समानाधिकरण्यं दृष्टं घटे। तावता आकाशस्यापि ध्वंसप्रतियोगित्वमस्तु इति पृष्टे मया तु व्याप्ति प्रदर्शिता खलु इति सः कश्चित् पूर्वपक्षी पृच्छेत्। तर्हि युष्माभिः इदम् अनुमानं खण्डयितुं किं कर्तव्यम्? अप्रयोजकत्वशङ्का प्रष्टव्या। आकाशस्य ध्वंसप्रतियोगित्वं मास्तु, आकाशत्व घटत्व अन्यतरवत्वमस्तु इति पृष्टे यदि आकाशस्य ध्वंसप्रतियोगित्वं न स्यात्, यदि हेतुर्न स्यात् तर्हि साध्यं, यदि ध्वंसप्रतियोगित्वं न स्यात् तर्हि हेतुरपि न स्यात् इति भवता वक्तव्यं। कुतो न स्यात्? किञ्चित् बाधकं वक्तव्यं। बाधकं वक्तुं न शक्यते। एवञ्च किं वदन्नस्मि, बाधकं वक्तुं न शक्यते। अप्रयोजकत्वशङ्कायां कृतायां बाधकतर्को
साधकतर्को नास्ति इति कृत्वैव तेन हेतुना ध्वंसप्रतियोगित्वं न सिद्ध्यति इति वक्तव्यम्। आकाशस्य ध्वंसप्रतियोगित्वं न सिद्ध्यति इति वक्तव्यम्। तथा च दृष्टान्ते समन्वयो जातः इति एतावता साध्यं साधयितुं न शक्यते। तद्वदेव अत्रापि आकाशः आकाशाभावः केवलान्वयी वृत्तिमत् प्रतियोगिका अवृत्तिमत् प्रतियोगिका अत्यन्ताभावत्वात् इत्येवं हेतौ प्रयुज्यमानेपि अनुकूलतर्को न वक्तुं शक्यते। अत्र अनुकूलतर्को नास्ति। भवता इदं चिन्तयितुं शक्यते, यदि आकाशाभावः सर्वत्र न स्यात् तर्हि किञ्चित् बाधकं वक्तुं शक्यते वा भवता? शक्यते इति वयं चिन्तयामः। एका कोटिः अग्रे उच्यते। पश्यन्तु, गगनाभावः यदि कुत्रचित् न स्यात् इत्युक्ते गगनाभावः सर्वत्र वर्तते इति वक्तव्यं नैयायिकमते। नैयायिकः इत्थं वदेत्, भोः गगनाभावः सर्वत्र वर्तते इति सर्वैः अङ्गीकर्तव्यं। यदि गगनाभावः कुत्रचित् न स्यात् तर्हि तत्र गगनस्य वृत्तित्वं स्यात्। एवञ्च गगनस्य वृत्तित्वं वारयितुं गगनाभावः सर्वत्र वर्तते इति वक्तव्यम्। अयमेव अनुकूलतर्कः मया उच्यते इति सः वदेत्। गगनाभावः यदि कुत्रचित् न स्यात् तर्हि तत्र यत्र गगनाभावो नास्ति तत्र गगनस्य वृत्तित्वं स्यात् इति आपादयितुं शक्यते वा? इत्युक्ते एवं आपादयितुं न शक्यते। यतोहि प्रमेयत्वादिधर्माः वर्तन्ते। पश्यन्तु, प्रमेयत्वम् अभिधेयत्वम् इत्यादयो धर्माः। प्रमेयत्वादिधर्माणाम् अभावः कुत्रापि नास्ति, तथापि तस्य वृत्तित्वं सर्वत्र अस्ति। एवञ्च वृत्तित्वे वृत्तित्वाभावे च इदं सर्वं प्रयोजकं न इति उक्तम् अवगम्यते वा? प्रमेयत्वं केवलान्वयधर्मः, सः सर्वत्र अस्ति। प्रमेयत्वं सर्वत्र अस्ति, अतः प्रमेयत्वस्य अभावः कुत्रापि नास्ति। प्रमेयत्वस्य अभावः कुत्रापि नास्ति चेदपि प्रमेयत्वस्य सर्वत्र वृत्तित्वमस्ति। गगनस्यापि इदमपि ज्ञातव्यं, गगनस्यापि कालिकसम्बन्धेन काले वृत्तित्वं स्वीक्रियते। नैयायिकैरपि गगनस्य कुत्रापि वृत्तित्वं नास्ति इत्युच्यते खलु, परन्तु कालिकसम्बन्धेन काले वृत्तित्वं नैयायिकैरपि स्वीक्रियते एव। एवञ्च भवतां किमपेक्षते? गगनस्य अवृत्तिपदार्थत्वं साधनीयं, तावदेव किल? गगनस्य अवृत्तिपदार्थत्वं साधयितुं किं वक्तव्यं? गगनाभावस्य सर्वत्र वृत्तित्वं समर्थनीयम् इति नास्ति। वयम् उपदिशामः इति त्वां वयम् उपदिशामः। किम् उपदिशामः? गगनस्य वृत्तिमत्पदार्थत्वं वारयितुं खलु इच्छसि त्वं, तर्हि एतावन्मात्रम् उच्यतां, गगनं वृत्तिपदार्थो न, गगनं वृत्तिपदार्थो न, मानाभावात् पर्याप्तम्। गगनस्य क्वचित् वृत्तित्वे मानं नास्ति। कुतः? गगनं वर्तते इति प्रतीतिर्नास्ति, अनुमानेनापि साधयितुं न शक्यते। इत्येवम् उक्त्वा गगनस्य वृत्तित्वं मानाभावादेव वारयतु भवान्। एवञ्च गगनस्य वृत्तित्वं मानाभावेनैव वारयितुं शक्यते इति स्थिते गगनस्य वृत्तित्वं वारयितुं गगनाभावस्य सर्वत्र वृत्तित्वं कल्पनीयम् इत्याधिकप्रसङ्गः। एवं नापेक्षते। एवञ्च गगनाभावस्य सर्वत्र वृत्तित्वम् अनुक्त्वापि गगनस्य वृत्तित्वं वारयितुं भवान् शक्नोति। वृत्तित्वे मानाभावादिति पर्याप्तम्। इयमपि रीतिः सम्भवति। तस्मात् अथतो गत्वा किं जातम्? एतावदलम्। एवञ्च गगनाभावस्य सर्वत्र वृत्तित्वनिरूपणाय किमपि प्रमाणं नास्ति इति उक्तम् अनुकूलतर्काभावात्। सामान्यतो दृष्टमात्रेण इत्युक्ते क्वचित् दृष्टान्ते समन्वयो जातः हेतुसाध्योः इत्येतावन्मात्रेण, अथवा प्रसिद्धेषु दृष्टान्तेषु समन्वयो दृश्यते इत्येतावन्मात्रेण वा, अनेकत्र समन्वयदर्शनेन वा, अनेकत्र सामानाधिकरण्यदर्शनेन वा, अन्ततो गत्वा व्यभिचारज्ञानं नास्ति इत्येतावन्मात्रेण वा साध्यं सिद्ध्यति इति नास्ति। अनुकूलतर्कः अपेक्षते। अन्यथा का आपत्तिः इत्युक्ते सामान्यतो दृष्टमात्रेण ध्वंसप्रागभावप्रतियोगित्वस्यापि सिद्धिप्रसङ्गात् आकाशे ध्वंसप्रतियोगित्वं प्रागभावप्रतियोगित्वम् इत्यादिकमपि सिद्ध्येत् इति।
अतः किं कर्तव्यं? साध्यस्य हेतु प्रयोज्यत्वं, हेतोः साध्य प्रयोजकत्वं वक्तव्यं, साध्यस्य असिद्धौ बाधकं वक्तव्यम्। एतत् सर्वम् उच्यते चेदेव अनुमानेन किञ्चित् साधयितुं शक्यते अस्माभिः। तदेव उक्तं, तद् व्यतिरेकेण कस्यचित् कार्यस्य अनुपपत्तेरभावाच्च इति। तद् व्यतिरेकेण कस्यचित् कार्यस्य अनुपपत्तेरभावाच्च, तद् व्यतिरेकेण इत्युक्ते आकाशाभावस्य केवलान्वयित्वं यदि न स्यात् तर्हि किञ्चित् कार्यं लोके अनुपपन्नम् इति भवता प्रदर्शनीयं। तथा प्रदर्शयितुं शक्यते वा? किमपि न शक्यते इति उच्यते। यथा पर्वतो वह्निमान् धूमात् इत्युक्ते धूमो वर्ततां धूमोस्तु वह्निर्मास्तु इति पृष्ठे किं वक्तव्यं? यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्। वह्निं विनापि यदि धूमः स्यात् तर्हि धूमस्य वह्निजन्यत्वं न स्यात्। धूमस्य वह्निजन्यत्वं यदि न स्यात् तर्हि धूमार्थिनः वह्नौ प्रवृत्तिर्न स्यात्। एतावत्पर्यन्तं स्वप्रवृत्तिव्याघातपर्यन्तं तर्को वक्तव्यः। तर्हि स्वप्रवृत्तिः कार्यं, कार्यस्य व्याघातः वक्तव्यः। एतस्य साध्यस्य अनङ्गीकारे, अस्मदभिमतस्य साध्यस्य अनङ्गीकारे इदम् अनुपपन्नं भवति लोके इति किञ्चित् कार्यानुपपत्तिर्वक्तव्या। तथा किमपि यदि वक्तुं न शक्यते तर्हि केनचित् हेतुना साध्यं साधयितुं न शक्यते इति आशयः। तद् व्यतिरेकेण कस्यचित् कार्यस्य अनुपपत्तेरभावाच्च। एवम् इदं समाप्तम्। एवं संयोगसम्बन्धेन घटवति भूतले समवायसम्बन्धेन घटाभाववत्वे मानाभावात् उक्तं खलु। संयोगेन घटवति भूतले समवायेन घटो नास्ति इत्येतद् वक्तुं न शक्यते। समवायेन घटो नास्ति इति भवता उच्यते, तस्य कोऽर्थः? घटसमवायो नास्ति इत्यर्थः। अतः संयोगेन घटवति भूतले घटः अस्त्येव, तस्मात् समवायेन घटो नास्ति इति न वक्तव्यं, घटः अस्त्येव तत्र। अतः घटः नास्ति इत्युच्यमानमपि तस्य अर्थस्तु कः? घटो नास्ति इति न, घटस्य समवायो नास्ति इत्यर्थः। घटप्रतियोगिकसमवायः तत्र भूतले नास्ति, किन्तु घटप्रतियोगिकसंयोग एव अस्ति इत्यर्थः वक्तव्यः। तेन किं तथैव वक्तव्यमिति को निर्बन्धः इत्युक्ते किञ्चित् लाघवमस्ति। लाघवेन घटात्यन्ताभावत्वेनैव घटसामानाधिकरण्यविरोधित्वकल्पनात् सम्बन्धविशेषप्रवेशे च गौरवात् इति किमुच्यते? प्रतिबद्धप्रतिबन्धकभावकल्पने किञ्चित् लाघवं भवति एवम् उच्यमाने सति इति अयमाशयः। तद्वत्ता बुद्धिं प्रति तदभाववत्ता निश्चयः प्रतिबन्धकः इति कश्चन न्यायो वर्तते। प्रतिबद्धप्रतिबन्धकभावः प्रसिद्धः। घटवत्ता बुद्धिं प्रति घटाभाववत्ता निश्चयः प्रतिबन्धकः इत्युच्यते। अत्र युष्माभिः किं कर्तव्यं? सम्बन्धविशेषः प्रवेशनीयः। येन सम्बन्धेन तद्वत्ता बुद्धिः तेनैव सम्बन्धेन तदभाववत्ता निश्चयः प्रतिबन्धकः इति विशिष्य वक्तव्यं त्वया। किमर्थं? यदि तथा नोच्यते तर्हि भवता वक्तव्यं संयोगसम्बन्धेन घटवत्ता बुद्धिं प्रति समवायसम्बन्धेन घटो नास्ति इति घटाभाववत्ता बुद्धेः प्रतिबन्धकत्वं स्यात्। यदि सम्बन्धविशेषम् अनादाय इत्युक्ते तद्वत्ता बुद्धौ, तद्वत्ता बुद्धिः इत्यत्र तद्वत्वं येन सम्बन्धेन इत्युक्ते यः आधेयतावच्छेदकसम्बन्धः अस्ति स एव तदभाववत्ता बुद्धौ प्रतियोगितावच्छेदकत्वेन निवेशनीयः वक्तव्यः। यदि तथा विवक्षा न क्रियते तर्हि किं भवति? प्रतिबद्धप्रतिबन्धकभावः विघटितो भवति। यतोहि संयोगेन तद्वत्ता बुद्धिं प्रति संयोगेन घटवत् भूतलं, संयोगेन भूतले भूतलं घटवत् इत्येवं घटवत्ता बुद्धिं प्रति घटाभाववान् इति घटाभाववत्ता बुद्धेः सामान्यतः प्रतिबन्धकत्वं यद्युच्यते, भूतलं घटाभाववत् इति बुद्धेः सामान्यतः यदि प्रतिबन्धकत्वं घटाभावबुद्धित्वेन घटाभावनिश्चयत्वेन यदि उच्यते तर्हि किं स्यात्? समवायेन घटो नास्ति इत्यस्याः बुद्धेरपि प्रतिबन्धकत्वं स्यात् इति भीत्या भवता किं कर्तव्यं? सम्बन्धविशेषः निवेशनीयः इति गौरवं तव।
मम तु इदं गौरवं नास्ति। कुतः? मया एतत् सर्वं न निवेश्यते। तद्वत्ता बुद्धिं प्रति तदभाववत्ता निश्चयः प्रतिबन्धकः इत्येवं तदभाववत्ता निश्चयत्वेनैव प्रतिबन्धकता मया वक्तुं शक्यते। कथं तर्हि तव अयं क्लेशो नास्ति वा इत्युक्ते नास्ति। यतोहि भवता यत् स्थलं प्रदर्शितं संयोगेन घटवति भूतले समवायेन घटो नास्ति इत्यस्याः बुद्धेः प्रतिबन्धकत्वं स्यात् इत्यापत्तिर्दत्ता खलु। सा आपत्तिर्मम नास्त्येव। किमर्थं? समवायेन घटो नास्ति इति या बुद्धिः इत्युक्ते संयोगेन घटवति भूतले समवायेन घटो नास्ति इति या बुद्धिः सा घटाभावं न विषयीकरोति, किन्तु घटसमवायाभावमेव विषयीकरोति इति कृत्वा तस्याः प्रतिबन्धकत्वं नास्ति। यतोहि समवायेन घटो नास्ति इत्यस्याः बुद्धेः घटसमवायाभावविषयकत्वात् न तु घटाभावविषयकत्वम् इति कृत्वा सा घटाभावविषयिणी एव न मन्मतरीत्या इति कृत्वा घटाभाव तदभावबुद्धित्वमेव तस्याः नास्ति इति कृत्वा तस्याः प्रतिबन्धकत्वम् तत्र आपादयितुमेव न शक्यते। भवता दूषणमेव आपादयितुं न शक्यते। यद् दूषणभयात् सम्बन्धविशेषः तत्र प्रतिबन्धकभाव निरूपणे तत्र प्रतिबन्धकतावच्छेदक घटकतया सम्बन्धो निवेशनीयः। भवता निवेशनीयः, मया तु न निवेशनीयः इति। तदेव उक्तं लाघवेन घटात्यन्ताभावत्वेनैव इत्युक्ते घटात्यन्ताभावनिश्चयत्वेनैव प्रतिबन्धकत्वं वक्तुं शक्यते। घटसामानाधिकरण्यविरोधित्वकल्पनात् इत्युक्ते घटवत्ता बुद्धिं प्रति घटाभाववत्ता निश्चयः प्रतिबन्धकः इत्येव। येन सम्बन्धेन तेन सम्बन्धेन इति तु न योजनीयम्। आधेयतावच्छेदकसम्बन्धः प्रतियोगितावच्छेदकसम्बन्धश्च नैव निवेशनीयः इति कृत्वा सम्बन्धविशेषप्रवेशे च गौरवं तवैव गौरवं सम्बन्धविशेषप्रवेशनीयः इति। अतः किमुच्यते? प्रवेशनाभावकृतलाघवाय किं कर्तव्यं? घटवति भूतले समवायेन घटो नास्ति इति उच्यमानमपि तत्र समवायेन घटाभावं समवायसम्बन्धावच्छिन्न घटनिष्ठप्रतियोगिताक अभावं न विषयीकरोति, किन्तु घटसमवायाभावं विषयीकरोति इत्युच्यताम् इति आशयः। इदं तु युष्माभिः प्रष्टव्यं। समवायेन घटो नास्ति इति यदा उच्यते तदा तृतीयान्तेन उल्लेखः अनुपपन्नः स्यात्। समवायेन घटो नास्ति इति इदानीं घटसमवायस्यैव अभावः उच्यते इत्युक्ते घटसमवायः अभावस्य प्रतियोगी जातः। तर्हि प्रतियोगिनः तृतीयान्तेन शब्देन उल्लेखो न युक्तः। एवञ्च प्रतीतेः अस्वारस्यं स्यात्। समवायेन घटो नास्ति इत्युक्ते समवायेन इत्युक्ते तृतीयायाः प्रतियोगितावच्छेदकत्वमेव तत्र प्रतीयते। सम्बन्धः प्रतियोगितावच्छेदकत्वेन भासते इत्येव प्रतीतिः। एवञ्च सम्बन्धस्तु प्रतियोगित्वेन न भासते, किन्तु प्रतियोगितावच्छेदकत्वेन भासते तृतीयया उल्लेखात्। तदिदम् अनुपपन्नं स्यात्। प्रतीतौ अस्वारस्यं स्यात् इति प्रष्टव्यं। तत्र वक्तव्यं प्रतीतौ अस्वारस्यम् इष्यते, अस्वरसैव इयं प्रतीतिः, गौणी प्रतीतिः इति वक्तव्यं। यतोहि घटवति भूतले संयोगेन घटवति भूतले समवायेन घटो नास्ति इति उल्लिख्यमाना या प्रतीतिः सा मुख्या प्रतीतिः इति केन वक्तव्यं? कस्यायम् आग्रहः? अस्याः मुख्यार्थसंरक्षणाय नापेक्षते। गौणी एव इयं बुद्धिः, न तु मुख्या। यतोहि संयोगेन घटवति घटो नास्ति इति कथम् उच्यते भवता? समवायेन घटो नास्ति इति। तर्हि घटो नास्ति इत्यर्थो न। घटसमवायो नास्ति इति वक्तव्ये भवान् समवायेन घटो नास्ति इति वदति। तस्मात् अस्याः प्रतीतेः स्वारस्य रक्षणाय किमपि अन्यथा कल्पनीयमिति नास्ति। अस्याः प्रतीतेः मुख्यार्थे स्वारस्यं नास्ति चेत् मास्तु इति। एवञ्च तदेव उक्तं घटसमवायाद्यभावमात्रविषयतया प्रतीतेरुपपत्तेः। अनन्तरम् आधाराधेयभावस्य प्रत्यक्षसिद्धत्वेन घटस्य आवृत्तित्वशङ्कानुदयात् इयम् अन्या शङ्का मध्ये कर्तव्या। मिथ्यात्ववादिना यत् यत्र प्रतीयते तत्रैव
तदभावः साध्यते चेत् यस्य अभावः साध्यते सः आवृत्तिपदार्थः इत्येवं सिद्ध्येत्। आवृत्तिपदार्थत्वमादाय मिथ्यात्वानुमाने अर्थान्तरं स्यात् इति दोषः उद्भावनीयः। इदानीं स्वप्रकारकप्रतीतिविशेष्यनिष्ठात्यन्ताभावप्रतियोगित्वं मिथ्यात्वं साध्यते। तर्हि घटः येन सम्बन्धेन यत्र प्रतीयते कपाले घट तत्रैव घटो नास्ति इति भवता साध्यते। एवञ्च यत्र यन्निष्ठाधेयतानिरूपिता अधिकरणता प्रतीतिः यत्र अस्ति तत्रैव तदत्यन्ताभावः साध्यते चेत् यत्र वर्तते इति यः पदार्थः अनुभूतः तत्र नास्ति इति भवता उच्यते। तर्हि अन्यत्र भवति वा? अन्यत्रापि न भवति इति अर्थात् सिद्धम्। एतेन किम् आयातम् इत्युक्ते घटः आवृत्तिपदार्थः इत्येव मिथ्यात्ववादिनाम् आशयः। एवञ्च प्रपञ्चः सर्वोऽपि यो यः पदार्थः एवं यस्य यस्य मिथ्यात्वं साध्यते तस्य सर्वस्यापि आवृत्तिपदार्थत्वं सिद्ध्येत्, न तु मिथ्यात्वं। वृत्तिपदार्थो न प्रपञ्चः इत्येव एतेन अनुमानेन सिद्ध्येत्, न तु मिथ्यात्वं सिद्ध्येत् इति कश्चित् शङ्केत। तं प्रति उत्तरमुच्यते एवम् अर्थान्तराशङ्का कर्तुं न शक्यते इति। तत्र अयं नियमः एतत् सिद्ध्या अर्थान्तरत्वं स्यात् इति किञ्चित् वक्तव्यम्। अनभिलषितम् अमुमंशमादाय साध्यं पर्यवस्येत् इति वक्तव्यं खलु। अनभिलषितार्थसिद्धिः अर्थान्तरता। पक्षे अभिलषितार्थसिद्धिं विनैव साध्यपर्यवसानम् अर्थान्तरता इति उक्तम्। तर्हि अनभिलषितं वादिनः अनभिलषितं किञ्चित् आदाय साध्यं पर्यवस्यति इति वक्तव्यम्। मिथ्यात्ववादिनः अनभिलषितं भवति जगतः आवृत्तिपदार्थत्वं। मिथ्यात्ववादी जगतः आवृत्तिपदार्थत्वं साधयितुं मिथ्यात्वानुमानं न प्रयुङ्क्ते, किन्तु मिथ्यात्वं साधयितुमेव। परन्तु पूर्वपक्षिणा आपादनं कृतम् अनेन मिथ्यात्वानुमानेन मिथ्यात्वं न सिद्ध्येत् किन्तु जगतः आवृत्तिपदार्थत्वं सिद्ध्येत् इति। परन्तु एवम् अर्थान्तरता आपादयितुं न शक्यते। यतोहि अनभिलषितार्थं कञ्चन आदाय अर्थान्तरतां वक्तुं मानान्तरविरोधो न स्यात्, तदा एव तथा आपादयितुं शक्यते। यतोहि घटादीनाम् आवृत्तिपदार्थत्वम् आदाय इदं साध्यं कदा पर्यवस्येत् इत्युक्ते घटादीनाम् आवृत्तिपदार्थत्वे साध्यमाने तत्र मानान्तरविरोधो यदि न स्यात् तदा एव। परन्तु घटादीनाम् आवृत्तिपदार्थत्वे साध्यमाने तत्र मानान्तरविरोधो वर्तते। यतोहि घटः वृत्तिपदार्थः इति तु प्रत्यक्षेण प्रकटं ज्ञायते इति कृत्वा प्रत्यक्षेण तस्य वृत्तिपदार्थत्वं सिद्धम् इति स्थितौ प्रत्यक्षविरुद्धम् आवृत्तिपदार्थत्वमादाय इदं साध्यं पर्यवस्यति इति भवता उपपादयितुं न शक्यते। तस्मात् एतादृशी अर्थान्तरता न अवकाशं लभते इति अत्र आशयः। अयमेव पङ्क्त्यर्थः। आधाराधेयभावस्य प्रत्यक्षसिद्धत्वेन घटस्य आवृत्तित्वशङ्का अनुदयात्। आवृत्तित्वमादाय अर्थान्तरत्वम् अनुमाने न भवति इत्याशयः। आवृत्तित्वशङ्कानुदयात्। अग्रे उक्तयुक्तेश्च न घटादेरत्यन्ताभावसामानाधिकरण्यम्। इदमपि घटादेः उक्तयुक्तेश्च घटादेरत्यन्ताभाव उक्तयुक्तेश्च न घटादेरत्यन्ताभावसामानाधिकरण्यम्। एवञ्च संयोगतदभावयोर्न एकाधिकरण्यम्। किमुच्यते? अव्याप्यवृत्तित्वमादाय अर्थान्तरतापि न वक्तुं शक्यते। यतोहि अव्याप्यवृत्तिपदार्थ एव नाङ्गीक्रियते इति। कश्चित् पदार्थः अव्याप्यवृत्तिः इत्युच्यमाने खलु तस्य अभावः स्वाधिकरणे वर्तते इत्यायाति। यतोहि अव्याप्यवृत्तित्वं नाम किं? स्वाधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वम् अव्याप्यवृत्तित्वम् इति। तदेव इदानीं युष्माकं मिथ्यात्वलक्षणम् इति सः पृच्छेत्। तथा न इत्युच्यते। इदम् अव्याप्यवृत्तित्वापेक्षया अन्यदेव मया उपपादयितुं शक्यते।
अपि च अव्याप्यवृत्तिपदार्थ एव नाङ्गीक्रियते इति। यतोहि स्वाधिकरणे स्वस्यैव अभावो वर्तते इति कथं भवता उच्यते इति चेत् कपिसंयोगम् उदाहृत्य उच्यते। कपिसंयोगः एकस्मिन्नेव वृक्षे अग्रे वर्तते, तदभावस्तु मूले वर्तते। तथा च एक एव वृक्षः कपिसंयोगस्य तदभावस्य च अधिकरणम्। तस्मात् स्वाधिकरणवृत्तिः यः अत्यन्ताभावः कपिसंयोगात्यन्ताभावः तत्प्रतियोगित्वं कपिसंयोगे अस्ति, इदमेव तस्य अव्याप्यवृत्तित्वम्। तदेव मिथ्यात्वस्यापि स्वरूपं युष्माभिः निरुच्यते इत्यापत्तिः दत्ता। तत्र उच्यते अव्याप्यवृत्तित्वं नास्ति, कश्चिदपि पदार्थः अव्याप्यवृत्तिर्नास्ति। तर्हि अग्रे वृक्षः कपिसंयोगी मूले न इति प्रतीतेः कोऽर्थः इति प्रष्टव्यम्। नैयायिकः किम् आलोचयति? अग्रे वृक्षः कपिसंयोगी इत्यस्ति, अथवा अग्रे वृक्षे कपिसंयोगः इत्यस्ति। इदं पश्यन्तु, अग्रे वृक्षे कपिसंयोगः। अग्रे वृक्षे इत्युक्ते अग्रे इत्यत्र सप्तम्याः अर्थो वक्तव्यः, वृक्षे इत्यत्रापि सप्तम्याः अर्थो वक्तव्यः। वृक्षे इत्यत्र सप्तम्याः अधिकरणत्वम् अर्थः उच्यते चेत् पुनः अग्रे इत्यस्यापि अधिकरणत्वम् अर्थः वक्तुं न शक्यते। एवञ्च वृक्षस्याप्यधिकरणत्वम् अग्रस्याप्यधिकरणत्वम् इति वक्तुम् अशक्यत्वात् अग्रे इत्यत्र सप्तम्याः अवच्छेदकत्वम् इत्यर्थः वक्तव्यः इत्यायाति। एवञ्च अग्रे इत्यत्र अग्रावच्छिन्ने इत्यर्थः, वृक्षे इत्यत्र वृक्षरूप अधिकरणे इत्यर्थः। एवञ्च उभयं योज्यते चेत् अग्रावच्छिन्ने वृक्षे इत्यर्थः। अग्रावच्छिन्न वृक्षनिष्ठ अधिकरणता इत्यायाति। अग्रावच्छिन्न वृक्षनिष्ठ अधिकरणता निरूपित आधेयतावान् कपिसंयोगः, अग्रे वृक्षे कपिसंयोगः इत्यस्य अर्थो लभ्यते। इदं सर्वैरपि वक्तव्यं। तथा च अग्रमेव अधिकरणम् इति न वक्तुं शक्यते। अग्रस्य अवच्छेदकत्वमेव वक्तव्यं, न तु अधिकरणत्वम्। अधिकरणं च वृक्ष एव इति स्थितिः। तर्हि वृक्षस्य अधिकरणत्वे स्वीकृते अग्रं मूलम् इत्येतद्वयम् अवच्छेदकं भवति। तथा च अग्रावच्छेदेन वृक्षे कपिसंयोगः अस्ति, मूलावच्छेदेन तदभावो वर्तते इत्येवं रीत्या एकाधिकरणे प्रतियोग्यभावयोः वृत्तित्वम् आगतम्। इत्थं खलु अव्याप्यवृत्तिपदार्थस्य अभावसामानाधिकरण्यं निरूप्यते। तत् कथं भवता वारयितुं शक्यते? अव्याप्यवृत्तिपदार्थो नास्ति इति कथं निरूप्यते इति चेत् किं वृक्षे कपिसंयोगः व्याप्य वर्तते वा? घटे घटत्वमिव, घटे घटत्वं यथा व्याप्य तिष्ठति तथा वृक्षे वृक्षरूपे अधिकरणे कपिसंयोगः व्याप्य वर्तते वा? कः आशयः तव इति पूर्वपक्षी पृच्छेत्। तदा तं प्रति वक्तव्यं तथा न, वृक्षे कपिसंयोगः व्याप्य तिष्ठति इति मया नोच्यते, किन्तु वृक्षः अधिकरणमेव न इति उच्यते। वृक्षः अधिकरणमेव न, किन्तु अग्रमेव अधिकरणं। यत् अवच्छेदकम् इति यत् त्वया उच्यते तदेव अधिकरणमिति वदिष्यामि, तदेव अधिकरणमिति वदिष्यामि। एवमेव कपिसंयोगाभावस्य अवच्छेदकं मूलं यत् त्वया उच्यते तदेव मूलं तस्य अधिकरणमिति कल्पयिष्यामि। एवञ्च अधिकरणे तत्रैव तदस्ति, यदवच्छेदेन यदस्ति इत्युच्यते तदवच्छेदमे तदवच्छेदकमेव तस्य अधिकरणं भवतु इति मया निरूपयितुं शक्यते इति वदामि। एवञ्च वृक्षः कपिसंयोगी तदभाववांश्च इति अवच्छेदकविशेष अनुल्लेखिनी प्रतीतिः कस्यापि नास्ति। कपिसंयोगदशायां कपिसंयोगी इत्येव प्रतीतिः अस्ति सर्वस्यापि। कपिसंयोगः यदा अस्ति तदा वृक्षः कपिसंयोगी इत्येव प्रतीतिः। सामान्यतः पश्यन्तु, स्वानुभवं पश्यन्तु, वृक्षः कपिसंयोगी तदभाववांश्च इति प्रतीतिर्न स्वरसा इत्येव उच्यते। तथा प्रतीतिरेव न स्वरसा। वृक्षः कपिसंयोगी तदभाववांश्च इति वृक्षम् आदाय प्रतीतिरेव न स्वरसा इति कुतो न निरूपणीयम्
इति सिद्धान्तिनाम् आशयः। तर्हि अग्रस्यैव अधिकरणत्वमस्तु अथवा एवं कुर्मः, अग्रत्वविशिष्टवृक्षस्य इति वा भवतु, अग्रत्वविशिष्टवृक्षस्य अधिकरणत्वं कपिसंयोगं प्रत्यधिकरणत्वं मूलत्वविशिष्टवृक्षस्य कपिसंयोगाभावं प्रत्यधिकरणत्वम् इति वा अस्तु। अग्रे वृक्षे कपिसंयोगः इति प्रतीतिर्निरूपणाय अग्रत्वविशिष्टवृक्षस्य कपिसंयोगं प्रत्यधिकरणत्वं मूलत्वविशिष्टवृक्षस्य कपिसंयोगाभावं प्रत्यधिकरणत्वं विशिष्टयोश्च भेदः, विशिष्टयोश्च भेदः, अग्रत्वविशिष्टवृक्षस्य मूलत्वविशिष्टवृक्षस्य च भेदः। विशिष्टयोर्द्वयोरपि विशिष्टरूपेण भेदः, वृक्षेण सह भेदाभेदः। एतत् सर्वं किञ्चित् व्युत्पत्ति विशेषः अपेक्षते एतद् अवगमनाय, तथापि मया उक्तं तावदेव। एवं रीत्या अद्वैतिनां निरूपणप्रक्रिया अस्ति, अग्रे अधिकं मास्तु। एवञ्च एवं रीत्या निरूपणसम्भवात् अग्रस्यैव अधिकरणत्वं यत्र यदवच्छेदने यत् प्रतीयते तदा अवच्छेदकस्यैव अधिकरणत्वमस्तु इत्येवं स्वीकारेण अव्याप्यवृत्तित्वं वारयितुं शक्यते। अव्याप्यवृत्तिपदार्थो नास्ति। एवञ्च तस्मिन्नेव अवच्छेदके इत्युक्ते अग्रे अग्ररूपे अवच्छेदके अवच्छेदकं यदा गृह्णीमः तत्रैव तस्य अत्यन्ताभावस्तु नास्ति, केनापि वक्तुं न शक्यते। अतः स्वाधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वरूपं स्वाधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वरूपम् अव्याप्यवृत्तित्वं नास्ति कस्यापि पदार्थस्य इति मया निरूपयितुं शक्यते इत्याशयः। एवञ्च संयोगतदभावयोर्न एकाधिकरण्यम् अग्रे वृक्षकपिसंयोगी मूले न इति प्रतीतेः अग्रमूलयोरेव संयोगतदभाववत्तया उपपत्तेः अग्रं मूलम् इति एतद्वयमेव अधिकरणम् इति उपपद्यते इत्यर्थः। तदा इत्युक्ते यदि पुनः एवं रूपेण युष्माभिः पर्यालोचयितुं शक्यते, एवं यदि निरूपयितुं शक्यते तर्हि एतादृशपरिष्कारविशेषाः नावश्यकाः। तदा सन्मात्रनिष्ठात्यन्ताभावप्रतियोगित्वमेव मिथ्यात्वं मन्तव्यम् इति। पूर्वं यदुक्तं तदेव मिथ्यात्वस्य स्वरूपम् अस्माभिः चिन्तयितुं शक्यते। एतादृशनिवेशादिकं नापेक्षते। सन्मात्रनिष्ठात्यन्ताभावप्रतियोगित्वं सद्रूपं यद्यदधिकरणं, सन्मात्रं नाम मात्रशब्दः कात्स्न्यार्थे, सन्मात्रं यदधिकरणं तन्निष्ठ सत्त्वेन रूपेण प्रतीयमानं यद्यदधिकरणं तत्तन्निष्ठ अत्यन्ताभावप्रतियोगित्वं। द्वेधा निरूपयितुं शक्यते। सत्त्वव्यापक अत्यन्ताभावप्रतियोगित्वम् अथवा सत्त्वाश्रयः यद्यत् सकलं तत्तन्निष्ठात्यन्ताभावप्रतियोगित्वम् इति साकल्यं निवेश्य वा व्यापकत्वं निवेश्य वा परिष्कर्तुं शक्यते। मिथ्यात्वलक्षणं सत्त्वव्यापक अत्यन्ताभावप्रतियोगित्वं। यत्र यत्र सत्त्वं तत्र तत्र विद्यमानो योऽत्यन्ताभावस्तत्प्रतियोगित्वम् अथवा सत्त्वाधिकरणं यद्यत् सकलम् इत्यर्थः तत्तन्निष्ठा अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इत्येवं मिथ्यात्वस्वरूपं निर्वक्तुं शक्यते। न च एवं सति भावाभावयोरविरोधात् तज्ज्ञानयोर्बाध्यबाधकभावो न स्यादिति वाच्यम्। भिन्नसत्ताकयोरविरोधेऽपि समसत्ताकयोर्विरोधादिति पंक्तिः। पश्यन्तु, एतावता भवता किं निरूपितम् इत्युक्ते स्वाधिकरणे स्वात्यन्ताभावो वर्तते इति निरूपितम्। प्रपञ्चः यत्र प्रतीयते तत्रैव तदत्यन्ताभावोऽपि भवता साध्यते। एवं सति प्रपंच तदभावयोः विरोधो नास्ति इत्यागतम्। भावाभावयोर्विरोधो नास्ति इत्यागतम्। कुतः? एकाधिकरणवृत्तित्वात्। मिथ्यात्वघटकः अत्यन्ताभावस्तु प्रतियोगी समानाधिकरण एव साध्यते। तावता अव्याप्यवृत्तित्वमादाय अर्थान्तरता न भवति इत्यपि उक्तम्। अव्याप्यवृत्तिपदार्थ अङ्गीकारपक्षे यदवच्छेदेन इत्यवच्छेदकविशेषः निवेश्यते अथवा अव्याप्यवृत्तिपदार्थ एव नाङ्गीक्रियते इति वा उभयथा वा एकेन अन्यतरेण मार्गेण किं शक्यते? अर्थान्तरता वारयितुं शक्यते। एवञ्च अव्याप्यवृत्तित्वस्य यत् स्वरूपं तदेव इदानीं पर्यवसितं किल इति मत्वा सः पृच्छति। एवं सति
भावाभावयोरविरोधात् मिथ्यात्ववादिनः मते मिथ्यात्वलक्षणघटकस्य अत्यन्ताभावस्य तत्प्रतियोगिनश्च सामानाधिकरण्यम् अङ्गीकृतम् इति कृत्वा तयोर्विरोधो नास्ति। तर्हि किं भवति? तत् ज्ञानयोर्बाध्यबाधकभावो न स्यात् इति। पश्यन्तु, ययोः एकाधिकरणवृत्तित्वं निश्चितं तयोर्मध्ये एकस्य ज्ञानम् अपरस्य ज्ञानस्य अपरवत्ता बुद्धिं प्रति बाधकं नास्ति। यथा कपिसंयोगस्य तदभावस्य च एकाधिकरणं वृत्तित्वम् अस्ति, समानाधिकरण्यम् अस्ति इति ये मन्यन्ते तेषां रीत्या पश्यन्तु, वृक्षः कपिसंयोगाभाववान् इति निश्चयः वृक्षः कपिसंयोगवान् इति निश्चयस्य बाधको नास्ति। किमर्थं? तयोः सामानाधिकरण्यात्, कयोः कपिसंयोग तदभावयोः सामानाधिकरण्ये अंगीक्रियमाणे कपिसंयोगाभाववत्ता निश्चयस्य कपिसंयोगवत्ता निश्चयं प्रति बाधकत्वमेव नास्ति। विषययोर्विरोधाभावे ज्ञानयोः कथं बाध्यबाधकभावः? तथा च मिथ्यात्वलक्षणघटकस्य अभावस्य प्रतियोगि सामानाधिकरण्ये अंगीक्रियमाणे तदाभावसिद्ध्यापि प्रपंचस्य पारमार्थिकसत्त्वं तत्त्वविरोधित्वं न स्यात्। प्रपंचवत्ता बुद्धेः बाध्यत्वं न स्यात्। प्रपंचाभाववत्ता बुद्धिः प्रपंचवत्ता बुद्धेः बाधिका न स्यात् इति शंका। शंका स्पष्टा अस्ति। पंक्तिं पठामि। न च एवं सति भावाभावयोरविरोधात् तद् ज्ञानयोर्बाध्यबाधकभावो न स्यादिति वाच्यं। भिन्नसत्ताकयोरविरोधेऽपि समसत्ताकयोर्विरोधात् इति। भिन्नसत्ताकयोः खलु अविरोधः, समसत्ताकयोर्विरोध एव अस्ति। मया च समसत्ताकत्वमेव उक्तं भावाभावयोः इति। अत्र किञ्चित् अभिप्रायः परिशीलनीयः। समसत्ताकयोर्विरोधो वर्तते, भिन्नसत्ताकयोः विरोधो न स्यात्, परन्तु समसत्ताकयोः भावाभावयोर्विरोधः अस्त्येव। इत्युक्ते सामान्यतः कः अर्थः? यस्मिन् भूतले घटः यस्मिन् भूतले घटाभावः व्यावहारिकः तस्मिन् भूतले घटो न व्यावहारिकः इति। यस्मिन् भूतले घटाभावो व्यावहारिकः तस्मिन् भूतले घटवत्ता बुद्धिः व्यावहारिकघटवत्तामादाय न निरूपयितुं शक्यते। व्यावहारिकत्वेन प्रतीयमानो घटः अथवा व्यावहारिकी या घटवत्ता बुद्धिः व्यावहारिकघटवत्ता बुद्धिः बुद्धौ व्यावहारिकत्वमिति न, घटम् अवगाहमाना बुद्धिः यदा घटाभाववत्तां यदा विषयीकरोति तदा सः व्यावहारिकघटविषयकबुद्धेः बाध्यत्वं भवति। तस्मात् किं भवति? तद्बुद्धेर्विषयीभूतः यः घटः सः व्यावहारिको न इति आगमिष्यति। इत्युक्ते इदं साधारणो विषयः अयं। यस्मिन् इदं पदार्थे रजतं दृष्टं तत्र व्यावहारिकः रजताभावः यदा ज्ञायते तदा रजतं व्यावहारिकं न इति ज्ञायते खलु। तस्मात् समसत्ताकयोर्विरोधः अस्त्येव। समसत्ताकयोर्विरोधः अस्त्येव। समसत्ताकत्वेन प्रतीयमानयोः विरोधः अस्त्येव। विरोधो नास्ति इति वक्तुं न शक्यते इति उक्तं। पङ्क्त्यर्थः ज्ञायते, प्रतीयते। अत्र किञ्चित् विचारणीयम्। इदानीं मिथ्यात्वलक्षणे अस्माभिः कीदृशः अभावः निवेशितः? प्रतियोगि समसत्ताकाभावः इति समसत्ताकत्वेन रूपेण अभावः निवेशितो वा इति प्रष्टव्यम्। प्रतियोगि समसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इति एवं रीत्या निवेशः कर्तुं शक्यते वा इति परीक्षणं कर्तव्यम्। न शक्यते इत्यायाति। किमर्थं? शुक्तिरूप्यस्थले समन्वयो न भवति। यतोहि तत्र प्रतियोगी प्रातिभासिकः, अभावस्तु व्यावहारिकः। तर्हि शुक्तिरूप्यस्थले प्रतियोगी समसत्ताकाभाव प्रतियोगित्वं शुक्तिरूप्यस्य नास्ति, किन्तु प्रतियोग्याधिकसत्ताकाभाव प्रतियोगित्वमेव शुक्तिरूप्यस्य अस्ति।
अस्तु तर्हि तदनुरोधेन प्रतियोग्य अधिकसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इति निवेशयितुं शक्यते वा इति पृष्टे तदपि न शक्यते। यतोहि मिथ्यात्वाभावः पारमार्थिकः इति पक्षे क्लेशो नास्ति। मिथ्यात्वाभावः इति न, क्षम्यतां, प्रपञ्चाभावः पारमार्थिकः इति आद्यपक्षे लक्षणघटकीभूतः अभावः पारमार्थिको वा व्यावहारिको वा प्रातिभासिको वा इति पृष्टं खलु। तत्र आद्यपक्षः आसीत् प्रपञ्चात्यन्ताभावः पारमार्थिकः इति। तर्हि प्रपञ्चात्यन्ताभावस्य पारमार्थिकत्वपक्षे प्रतियोग्य अधिकसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इत्यस्य समन्वयो भवति। परन्तु द्वितीय पक्षे समन्वयो न स्यात्। यदि प्रतियोग्य अधिकसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इति उच्यते तर्हि द्वितीय पक्षे समन्वयो न भवति। यतोहि द्वितीय पक्षे प्रपंच अत्यन्ताभावः व्यावहारिकः, प्रपंचोपि व्यावहारिकः इति स्वीकृतं। तस्मात् अत्यन्ताभावस्य प्रपंचापेक्षया अधिकसत्ता नास्ति। तर्हि किं कर्तव्यम् इत्युक्ते उभयसाधारण्येन इत्युक्ते प्रतियोग्यपेक्षया अत्यन्ताभावः अधिकसत्ताको वा भवतु समसत्ताको वा भवतु न्यूनसत्ताको न भवेत् इति खलु आशयः। तर्हि अनेन अभिप्रायेण प्रतियोग्य न्यूनसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इति निर्वचनं कर्तव्यम् इति भाति। प्रतियोग्य न्यूनसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम्। इदानीं प्रपञ्चात्यन्ताभावस्य व्यावहारिकत्वपक्षेपि समन्वयो भवति। यतः प्रतियोगी प्रपञ्चः सः व्यावहारिकसत्ताकः, तदा न्यूनसत्ताकः अत्यन्ताभावः प्रपञ्चात्यन्ताभावः लभ्यते। समसत्ताकत्वात् अन्यूनसत्ताकत्वम् अत्यन्ताभावे अस्ति इति योजयितुं शक्यते। शुक्तिरूप्यात्यन्ताभावेपि योजयितुं शक्यते। तत्र शुक्तिरूप्यस्य अत्यन्ताभावः शुक्तिरूप्यापेक्षया अधिकसत्ताकः, तथापि अन्यूनसत्ताकत्वं तु अस्ति, न्यूनसत्ताकत्वं तु नास्ति खलु। तस्मात् समसत्ताकत्वे वा अधिकसत्ताकत्वे वा यथा समन्वयो भवति तथा प्रतियोग्य न्यूनसत्ताकात्यन्ताभाव प्रतियोगित्वं मिथ्यात्वम् इत्येवं रीत्या परिष्कारः युज्यते इति भाति। परन्तु इदमपि न युज्यते। किमर्थम् इत्युक्ते शुक्तिरूप्ये एकवारं समन्वयं कुर्वन्तु, पश्यामः। प्रतियोगी शुक्तिरूप्यं, प्रतियोग्य अन्यूनसत्ताकः यः अत्यन्ताभावः इत्युक्ते शुक्तिरूप्यात्यन्ताभावः, व्यावहारिकः शुक्तिरूप्यात्यन्ताभावः, तत् प्रतियोगित्वं शुक्तिरूप्ये अस्ति इति समन्वयः कर्तुं शक्यते खलु। किमर्थं समन्वयकरणे कः क्लेशः इति युष्माकं चिन्ता स्यात्। एवं समन्वयः कर्तुं शक्यमासीत्, परन्तु विचार्यमाणे एवमपि अत्र समन्वयो न भवति इति प्रदर्शयिष्यामि। कथमित्युक्ते अन्यूनसत्ताकत्वं नाम किम् इत्युक्ते न्यूनसत्ताकत्व अभावः अन्यूनसत्ताकत्वम् इति वक्तव्यम्। न्यूनसत्ताकत्वाभावः खलु अन्यूनसत्ताकत्वं। तर्हि प्रतियोगिपदेन शुक्तिरूप्यस्य ग्रहणे तस्य या सत्ता प्रातिभासिकसत्ता तदपेक्षया न्यूनसत्ता इत्यनेन का सत्ता गृह्यते? कापि सत्ता ग्रहीतुं न शक्यते प्रातिभासिकसत्तापेक्षया न्यूनसत्तायाः अप्रसिद्धत्वात्। क्लेशः अवगतो वा? एवञ्च प्रातिभासिकसत्तापेक्षया न्यूनसत्तायाः अप्रसिद्धत्वात् अन्यूनसत्ताकत्वं निरूपयितुं न शक्यते प्रतियोग्यप्रसिद्ध्या अभावाप्रसिद्धिः। एवञ्च प्रतियोग्य सत्ताकत्वम् अत्यन्ताभावे निवेश्यते चेदपि सर्वत्र समन्वयो न भवति। तस्मात् किं कर्तव्यं? किं निवेशनीयम् इत्युक्ते अत्यन्तलाघवेन एतत् सर्वं त्यक्त्वा प्रातिभासिकान्यत्वेन अभावो विशेषणीयः। प्रातिभासिकान्य अत्यन्ताभाव प्रतियोगित्वम् इत्युक्ते मिथ्यात्वलक्षणघटकः अत्यन्ताभावः प्रातिभासिको न भवेत् इत्येव। प्रथमकल्पानुसारेण पारमार्थिको वा भवतु व्यावहारिको वा भवतु, शुक्तिरूप्यस्याप्यभावः व्यावहारिकः, प्रपञ्चस्याप्यभावः द्वितीयकल्परीत्या व्यावहारिक एव, प्रथमकल्परीत्या पारमार्थिकः। अस्तु नाम सर्वथापि तु प्रातिभासिको न। एवञ्च प्रातिभासिकं कञ्चन अभावमादाय निषिध्यमानत्वात् मिथ्यात्वं न सिद्ध्यति इत्यागतम्।
स्वप्ने तर्हि कथं स्वाप्निकगजस्य मिथ्यात्वं कथम् इत्युक्ते स्वाप्निकेन अत्यन्ताभावेन निषिद्धत्वात् खलु मिथ्यात्वं वक्तव्यम्। उभयोरप्यभावयोः तत्र बाधकस्य अभावस्य इत्युक्ते अभावस्य प्रातिभासिकत्वमेव तत्र अस्ति इति चेत् तत्रापि मास्तु, व्यावहारिकेण निषेधेनैव उभयोरपि मिथ्यात्वं सिद्ध्यतु इत्यपि वक्तुं शक्यम्। एतत् सर्वम् इतोपि परीक्षणीयम्। एका कोटिः मया उक्ता इत्येव। अत्र अस्य सर्वस्य विचारस्य परिसमाप्तिः इति नास्ति, अग्रे अग्रे विचाराः भवन्त्येव। एका रीतिः प्रदर्शिता, अस्यापि अस्याः अपि रीतेः किञ्चित् खण्डनादिकमस्ति। एवञ्च अयं विस्तरेण विचारणीयो विषयः इति एतावता अग्रे गमिष्यामि। एवञ्च अन्ततो गत्वा किमस्ति, प्रातिभासिकान्येन अभावेन व्यावहारिकेण अभावेन यदा व्यावहारिकः अभावः यदा साध्यते तदा तत् प्रतियोगिनः पारमार्थिकसत्ता बाधिता भवत्येव इति। व्यावहारिकः प्रपञ्चात्यन्ताभावः यदा ब्रह्मणि साध्यते तर्हि प्रपञ्चस्य पारमार्थिकसत्तां प्रति विरोधित्वं तस्य भवत्येव। सामानाधिकरण्यमस्तु तथापि विरोधित्वं सिद्ध्यति। कथं तत् सामानाधिकरण्यमस्ति विरोधित्वं सिद्ध्यति इति कोऽर्थः इत्युक्ते अत्र सामानाधिकरण्याभावो न विरोधित्वं, किन्तु विरोधित्वं नाम किं, प्रपञ्च पारमार्थिकत्वे विरोधित्वम् इति अर्थः। इदं सूक्ष्मम् अवगन्तव्यं। प्रपञ्च पारमार्थिकत्वे विरोधित्वं सिद्ध्यति। प्रपञ्च पारमार्थिकत्व विरोधी मिथ्यात्वं, विरोधि मिथ्यात्वं, प्रपञ्च मिथ्यात्वं साधयितुमेव अयं यत्नः क्रियते। तदर्थं व्यावहारिकः प्रपञ्च समानाधिकरण एव। व्यावहारिकः अत्यन्ताभावः साध्यते चेत् अलम्। सामानाधिकरण्यस्य सत्त्वेपि मिथ्यात्वलक्षणघटकस्य अत्यन्ताभावस्य प्रतियोगि सामानाधिकरण्ये स्थिते सत्यपि प्रतियोगिनः पारमार्थिकत्वभञ्जकत्वमस्त्येव, प्रपञ्चस्य पारमार्थिक सत्ताभञ्जकत्वमस्त्येव इति कृत्वा इदमेव प्रपञ्चविरोधित्वं। तस्मात् सामानाधिकरण्ये अन्यमात्रेण विरोधित्वं नास्ति इति न आयाति इति। प्रपञ्चवत्ता बुद्धेः बाध्यत्वम् आयाति इति खलु आशयः। प्रपञ्चवत्ता बुद्धेः बाध्यत्वम् आयाति कथम् इत्युक्ते व्यावहारिकप्रपञ्चवत्ता बुद्धेः बाध्यत्वं नापेक्षते अस्माकं। पारमार्थिकत्वविशिष्टप्रपञ्चवत्ता बुद्धेः बाध्यत्वमस्ति, तत् पर्याप्तं। प्रपञ्चाभाववत्ता बुद्धिः प्रपञ्चवत्ता बुद्धिं कथं बाधते इति पृष्टम्। अवश्यं बाधते। कथं बाधते इत्युक्ते व्यावहारिकप्रपञ्चात्यन्ताभाववत्ता बुद्धिः पारमार्थिकत्वविशिष्टप्रपञ्चवत्ता बुद्धिं बाधते चेत् पर्याप्तं, प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति। इत्येवं रीत्या अत्र विरोधिमिथ्यात्वं सत्यत्वविरोधिमिथ्यात्वम् अनेन अनुमानेन साधयितुं शक्यते इति अत्र अभिप्रायः। यत्र भूतले यस्य घटस्य आत्यन्ताभावः व्यावहारिकः तत्र सः घटो न व्यावहारिकः इति नियमात्। इत्युक्ते समसत्ताकयोर्विरोधः अस्ति एव, तस्मात् विरोधित्वं वक्तुं शक्यते। अत्र समसत्ताकत्वमेव मया, यद्यपि समसत्ताकत्वेन निवेशो नास्ति, निवेशः केन रूपेण इति विस्तरेण विद्वद्भिः विचारणीयो विषयः। तत् कथञ्चित् वा अस्तु, प्रकृते तु अत्यन्ताभावो व्यावहारिकः गृहीतः अस्ति। मिथ्यात्वलक्षणघटकः अत्यन्ताभावः प्रपञ्च मिथ्यात्वानुमाने साध्यत्वेन निर्दिश्यमाने स्वरूपे व्यावहारिकः अत्यन्ताभावः प्रवेशितः। तत्र क्लेशो नास्ति। व्यावहारिकः अत्यन्ताभावः यदा प्रवेश्यते तर्हि तस्य प्रतियोगी विरोधित्वम् आयाति। प्रतियोगी विरोधित्वं पूर्वोक्तरीत्या निरूपणीयम्। इतः परम् अग्रे एतदुपरि किञ्चित् प्रश्नः विचारश्च अस्ति। एतावता अद्य समाप्यते। श्वः भानुवासरः पाठो नास्ति, परश्वः अग्रे अनुवर्तनं करिष्यामः। श्रीगुरुभ्यो नमः। तत्सत्।
संस्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते